वासुदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् ॐ आदित्याय विद्महे मार्ताण्डाय धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ आदित्याय विद्महे मार्ताण्डाय धीमहि तन्नो सूर्यः प्रचोदयात्। रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्म विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् बृंहितं तेजसां पुञ्जं वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम् ॐ आदित्याय विद्महे मार्ताण्डाय धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ आदित्याय विद्महे मार्ताण्डाय धीमहि तन्नो सूर्यः प्रचोदयात्। विश्वेशं विश्वकर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् ॐ आदित्याय विद्महे मार्ताण्डाय धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ आदित्याय विद्महे मार्ताण्डाय धीमहि तन्नो सूर्यः प्रचोदयात्।